ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनमे वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्यै ओम नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। अखिलचर्लवेणुगोपाल दत्तात्रेयाय नमः। ओम यमधर्मराजाय नमः। यमाष्टकम् नावित्युवाच तपसा धर्ममाराध्य उत्तरे भास्करः पुरा धर्मं सूर्यसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनमिति तं प्रणमाम्यहम्। येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। विभक्तिदण्डं दण्डाय पापिनां श्रुतिहेतवे नमामि तं दण्डधरं यस्यास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। आत्मारामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमस्तकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठेत् नित्यं भक्ति समन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम् इति श्रीमद्देवी भागवते महापुराणे नवमस्कन्धे एकत्रिंशोऽध्यायः। यमाष्टकं सम्पूर्णम्। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। ओम शांति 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 स्वस्ति।